सिद्धिप्राप्तवाप्यार्थसिद्ध्यर्थं ग्रहस्य अष्टैश्वर्यकृपाकटाक्षसिद्ध्यर्थं देशकालपारङ्गभिवृद्धिप्राप्तवाप्यार्थसिद्ध्यर्थम् उद्योग पुनर्प्राप्तवाप्यार्थसिद्ध्यर्थं तृक्वटी सत्यभागवदाश्रम नवनीतकृष्णस्वामी विष्णुसहस्रनामार्चनं उदयकृष्णं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमः विश्वस्मै नमः विष्णवे नमः वषट्कराय नमः भूतभव्यप्रदय नमः भावाय नमः भूतात्मने नमः भूतभावाय नमः भूतात्मने नमः परमात्मने नमः मुक्तानां परमाध्याय नमः अध्याय नमः पुरुषाय नमः क्षेत्रज्ञाय नमः नमः योगाय नमः योगदामित्राय नमः पुरुषेश्वराय नमः नारसिंहपुरुषाय नमः श्रीमदे नमः ॐ केशवाय नमः पुरुषोत्तमाय नमः सर्वाय नमः सर्वस्मै नमः शिवाय नमः स्थानं विधाते नमः नमः शम्भवाय नमः दारुणाय नमः कर्तरे नमः प्रभाय नमः पप्रगन्मेश्वराय नमः स्वामिवे नमः शम्भवे नमः आदित्याय नमः सुराक्षाय नमः महाश्वनाय नमः नादिदात्ताय नमः दात्रे नमः दात्रे नमः दादुत्तमाय नमः परमेयाय नमः ऋषिकेशाय नमः पद्मनाभाय नमः मरप्रदाय नमः शरण्य नमः मनवे नमः सर्वष्ठाय नमः सवराप्रदाय नमः क्राय नमः शाश्वताय नमः कृष्णाय नमः मृगदाक्षाय नमः प्रदर्शनाय नमः प्रधाय दुर्गात्मने नमः पवित्रामङ्गलस्मै नमः ईशानाय नमः प्राणदाय नमः प्राणाय नमः ज्येष्ठाय नमः श्रेष्ठाय नमः जाताय नमः हिरण्यगर्भाय नमः भूगर्भाय नमः माधवाय नमः दूरधनाय नमः ईश्वराय नमः विक्रमणे नमः धन्वने नमः मेधाविक्रमाय नमः क्रमाय नमः उत्तमाय पुराध्यक्षाय नमः गदग्ने नमः क्रमाय नमः उत्तमाय नमः दुराध्यक्षाय नमः मृदज्ञाय नमः हृदयाय नमः आत्मने नमः श्रेष्ठाय नमः विश्वसरेशाय नमः प्रजाभवनाय नमः हरे नमः संवत्सराय नमः व्यालाय नमः प्रत्याय नमः सर्वदर्शाय नमः साय नमः सर्वेश्वराय नमः सिद्धाय नमः सिद्धये नमः सर्वादय नमः अच्युताय नमः विषाव मामे आत्मने सर्वे गुणस्ते नमः सुमनसे नमः सत्याय नमः संविधाय नमः समात्मने समाय नमो वै नमः पुरवीगाक्षाय नमः शकर्मणे नमः रुद्राय नमः वेतरे नमः परवे नमः सुशिश्रवसे अमृताय नमः शाश्वताय नमः शाश्वतस्थानवे नमः मरोरहाय नमः महा दपसे नमः सर्वगाय नमः सर्वपाणवे नमः स्वक्षणाय नमः जनार्दनाय नमः वेदाय नमः वेदते नमः अभ्याय नमः वेदङ्गाय नमः वेदते नमः हम कवये नमः लोकाध्यक्षं गुरुवाध्यक्षं धर्माध्यक्षिताकृतये नमः सदोषात्मने सदुर्व्यूहाय नमः सदुर्नष्टाय नमः सदुर्गृहाय नमः प्रादिष्णभूषणे नमः भक्ताय नमः सैष्णवे जगदाय जनकाय नमः विषाय नमः क्षेत्रे नमः विश्वयोनये नमः पुनर्वसे नमः उपेन्द्राय नमः वामनाय नमः प्रांसवे नमः अमोघाय नमः ॐ सुजयाय नमः उजिताय नमः अधीन्द्राय नमः सर्गाय नमः सर्गाय नमः तदात्मनियमाय नमः नियमाय नमः वेद्याय नमः वेद्याय नमः सदायुगणे विरत्ने नमः माधवाय नमः मदवे नमः अधीन्द्राय नमः महामाय महोत्साय नमः बालाय महावते नमः महावीर्याय नमः महाशक्त्यै नमः नित्यश्रीमदे नमः मम्यात्मने नमः महेश्वासाय नमः महेत्वत्रे नमः श्रीनिवासाय नमः प्राणनिधये नमः अनिरुद्धाय नमः सुरानन्दाय नमः गोविन्दाय नमः गोविन्दाय नमः दमनाय नमः अंशाय नमः सुवर्णाय नमः सुगोत्तमाय निरण्यापाय नमः सुतभुजाय नमः उत्तनापाय नमः सादर अमृत्याय नमः सर्वत्र सिंहाय नमः सन्धात्र्याय नमः सन्धिमदे नमः स्त्राय नमः झाय नमः दुर्मक्षणाय नमः शास्त्रविस्ताराय नमः सुरारिग्ने नमः गुरुदाय गुरुत्तमाय नमः धाम्ने नमः सत्याय नमः सत्यपराक्रमाय नमः निमिषाय नमः शक्रिणे नमः शत्रुदारदे नमः अग्रण्ये नमः ग्राम्ये नमः श्रीमदे न्यायाय नमः नेत्रे नमः सम्राय सहस्रमूर्तिस्वात्मने नमः सहस्राक्ष सहस्रवते आवर्तने सम्प्रदाय समृद्धाय नमः वह्नये नमः अनिलाय नमः धरणिधराय नमः सुप्रसन्नाय नमः प्रसन्नात्मने विश्वप्रदे नमः विश्वपदे नमः विपे नमः सत्कर्त्रे नमः साधवे नमः जनवे नमः नारायणाय नमः नारायण नमः संज्ञेयाय नमः प्रमेयाय नमः शिष्टाय नमः इष्टकृते नमः सुशये नमः सिद्धार्थाय नमः सिद्धिसङ्कल्पाय नमः सिद्धानाय सिद्धिसाधनाय नमः शाहिनाय नमः वृषभणे नमः विष्णवे नमः विश्वबलबनाय नमः क्षोधराय नमः वर्तमानाय नमः वर्तमानाय नमः विद्याय नमः श्रुतिसागराय नमः सुमुजाय नमः दुर्तराय नमः अग्ने नमः महेन्द्राय वसुधाय नमः वसवे नमः अनेकरूपाय नमः बृहद्रूपाय नमः प्रकाशाय नमः वजस्तेजोत्थराय नमः प्रकाशात्मनिर्तारणाय मृत्ताय नमः अष्टाक्षाय मन्त्राय नमः चन्द्राभास्कृते नमः अमृतां सुद्वाय नमः बाणवे नमः शशनिशेषाय नमः औषधाय जगत्सेदे सत्यधर्मपर भूतभव्यवन्नाथाय नमः ॐ भवनाय नमः भवनाय नमः नलाय नमः कामकृताय नमः नाथाय नमः कामाय नमः कामप्रदाय नमः पर्वये नमः युगादिकृताय युगावर्ताय कामाय नमः महासनाय नमः अतृष्याय नमः व्याप्तरूपाय नमः सहस्रानन्दनिष्ठाय नमः शिष्टाय नमः श्रेष्ठाय नमः शिखण्डिने नमः ईशाय नमः क्रोधकर्त्रे नमः क्रोधकर्त्रे नमः विश्वभागवे नमः महीधराय नमः अच्युताय नमः हृदाय नमः प्राणाय नमः प्राणदाय नमः वासभानुजाय नमः भवानिदाय नमः प्रमथ्याय नमः दृष्टाय नमः स्कन्दाय नमः सुन्दरदुर्याय नमः वरदाय नमः वायुवाहनाय नमः वासुदेवाय नमः बृहत्पाणवे आदिदेव पुरन्दराय नमः शोकाय नमः दाराय नमः सूराय नमः। कुबेरेन्म जनेश्वरानुगुणान्म सदावर्तिनेन्म पद्मयक्षायन् पद्मनाभारन्दाक्षायन् पद्माकृष्णेन्म सर्वप्रदेन्म मार्तरेन्म रुद्रायन् दात्मन आरक्षायन्म घटत्वजायन्म तुलायन्म सर्वान् दीपायन् समेत्यन्म हविर्हरेन्म सर्वक्षणक्षण लक्ष्मीवते नमः। हंसविज्ञान्म क्षरायन्म रोदायन्म मातायन्म वेदायन्म दामोदरायन्म सहायन्म महामरिद्रायन्म महामायन्म अमदासनायन्म उत्वायन्म शोभनायन्म देवायन्म श्रीगर्भायन्म परमेश्वरायन्म करुणायन्म कारणायन्म कर्त्रयन्म कर्त्रयन्म गहनायन्म भुवनायन्म व्यवस्थानायन्म संस्थानायन्म स्थानायन्म ध्रुवायन्म परत्र परमुष्टायन्म दुष्टायन्म पुष्टायन्म हंसभैक्षणायन्म रामायन्म विरमायन्म वर्षायन्म मार्गायन्म न्यायन्म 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 वीरायन्म सत्यनाथ श्रेष्ठायन्म धर्मायन्म धर्मोत्तमायन्म वैकुण्ठायन्म पुरुषायन्म प्राणायन्म प्राणायन्म पृथ्वीन्म हिरण्यगर्भायन्म सत्पृथ्वीन्म व्यक्तरूपायन्म वायुव अधोक्षयायन्म ऋतुवैन्म सुदर्शनायन्म कालायन्म परमेश्वरिक्रायन्म संवत्सरायन्म दक्षिणायन्म श्रमायन्म विस्तारायन्म स्थावरस्थान प्रमाणान् बीजाभ्यायन्म हर्तायन्म अनन्तायन्म महाघोषायन्म महाभूतायन्म निर्णय सृष्टायन्म भुवन्म धर्म महामाय नक्षत्रनेम्यन्म नक्षत्रनेन्म क्षमायन्म क्षमायन्म समीहनायन्म अध्यायन्म अध्यायन्म ज्ञानविदन्म स्तरायन्म स्थान सर्वदर्शिनीन्म विबुधात्मने सर्वज्ञानात्मन सुहृदायन्म सुमुगायन्म सूक्ष्मायन् सुभोक्षायन्म सुहृदायन्म सुहृदयन्म मनोहरायन्म विगतक्रोधायन्म वीरबाहवेन्म स्वसायन्म व्यामिन्म नैकात्मकर्मकृतवस्नेवस्नेन्म रत्नगर्भायन्म धनेश्वर धर्मज्ञेन्म धर्मज्ञेन्म दर्पणेन्म सदैन्म सदैन्म अक्षरायन्म अक्षरायन्म विद्यार्थेन्म सहस्रांसवेन्म दात्रेन्म दक्षिणे नमः। तवस्नेमिनेन्म स्वस्तिदाय नमः सिंहाय नमः भूतमहेश्वराय नमः आदिदेवाय नमः महादेवाय नमः देवसदेवताय उत्तरगोप्ते गोप्तराय नमः पुरागत शरीरप्तेन भोक्तराय कविन्द्राय पूजा सोमाय नमः दाय नमः सोमाय नमः गुरुदेव नमः पुरुषोत्तमयाय नमः जय नमः सत्यसन्धाय नमः दासराय सातनाथ जीवाय नमः विनीताक्षाय नमः मुक्ताय नमः अमितविक्रमाय नमः अम्बोनदीय नमः आनन्दात्मने महादेशाय नमः वन्दगाय नमः जय नमः स्वाभाभ्याय नमः चिदामित्राय नमः प्रमोद नन्दाय नमः ओं सत्यधर्मेण त्रिविक्रमाक्षेण सदाशिवदक्षाय नमः ओं हरिदेवदेन त्रिपदाय नमः त्रिजातक्षाय नमः महाशृङ्गाय नमः ओं महावराहाय नमः गोविन्दाय नमः ओं सुषेणाय नमः गणगादेवुद्धाय नमः पितराय नमः गहनाय नमः गुप्ताय नमः शक्ताय नमः अजिताय नमः कृष्णाय नमः सुधराय नमः चन्द्रकृष्णाय नमः सुराय नमः वर्णाय नमः वर्णाय नमः पुष्पराक्षाय नमः महावंशाय नमः आनन्दिन मणमण्डलाय नमः आदित्याय नमः ज्योतिरात्राय नमः सहिष्णवे नमः देशत्तमाय नमः सुगन्धवे नमः मण्डपर्शवे नमः तारणाय नमः त्रिप्रदाय नमः त्रिप्रदशे नमः सर्वव्यासाय नमः सर्वतो विजय नमः त्रिसाम्ये नमः समाय नमः साम्ये निर्वाणदर्शनाय नमः सन्न्यासकृदय नमः समाय नमः शान्ताय नमः निष्ठाय नमः हवं शान्तिय नमः पराय नमः शुभङ्गाय नमः शान्तिताय नमः श्रेष्ठाय नमः कुन्दाय कुलेशाय नमः गोविन्दाय गोप्त्राय नमः वृषावाक्षाय नमः निर्वृषप्रियाय निर्बन्धाय नमः संक्षेत्राय नमः शैवकृताय शिवाय शिवसाय शिवासाय शिवते शिवदाम्बराय नमः श्रीधराय नमः श्रीशाय नमः श्रीनिधि शिवराय नमः श्रीधराय नमः श्रीधराय नमः श्रेष्ठमदाय नमः लोकाध्यक्षाय नमः स्वक्षाय नमः सुंगाय नमः सदानन्दाय नमः नन्दिने नमः ज्योतिर्गणेश्वर जिदात्मनिधयात्मने सत्कृत्ने छिन्नसंशयवदनाय नमः सर्वदर्शनानिशाय नमः शाश्वतस्त्रयाय भूषणाय भूषणाय भूदेयाय नमः विशोभनाय नमः ओं शोभनाशनाय चष्मदक्षिदाय कुम्भाय नमः ओं सिद्धात्मनिधोदनाय नमः लुप्ताप्रमत्याय नमः प्रद्युम्नाय नमः ओं अमितविक्रमाय कान्तिवीराय नमः सौराय नमः हं सूरजने त्रिलोकात्मने त्रिलोकेश केशवने केशिने नमः हं हरे नमः कामदेवाय कामर कामने कान्ताय नमः धर्माणि कृष्णवे नमः हं वीराय नमः ओं आनन्दाय नमः धन्याय ब्रह्मण्याय ब्रह्मणे नमः ओं ब्रह्मदाय नमः ओं ब्रह्मणे नमः ब्रह्मज्ञाय नमः ब्राह्मणप्रियाय नमः महाक्रमाय नमः महाकर्मणे नमः महा तेजसे नमः महाकराय नमः महाक्रदवे नमः अध्याय नमः महायज्ञाय नमः महाभिषाय नमः स्तव्याय नमः स्तवप्रियाय नमः स्तोत्राय नमः सूत्ररणप्रपुण्यप्रपुण्याय नमः पुण्यकृताय अनामयाय नमः मनोजाय तितरवसरसप्रदाय नमः वासुदेवाय नमः शिवाय वशमनसे नमः नमः ओं वृक्षाय नमः सत्यत्रे नमः सत्पदे नमः ओं सद्भूताय नमः सत्पराय नमः सूरसनिवासाय शनिवासाय नमः शिवावासाय भूतावासाय नमः वासुदेवाय नमः सर्वासु निलयाय नमः अनलाय नमः तर्पक्ने नमः तर्पते नमः तत्ताय नमः तत्पराय नमः पराजिताय नमः विश्वमुक्ते नमः वित्तमूर्तिने नमः मनेरुक्तिने मूर्तिने नमः अभ्यर्थाय नमः सदन सनातनाय नैकेस्मिन् काय कस्मै यस्मै तस्मै परित्मन् लोकबन्धु लोकनाथाय बाधवाय नमः भक्तवत्सलाय नमः स्वर्णाय नमः एवं सन्दनागतिगिरक्ने नमः विषमाय नमः शून्याय नमः मुक्ताक्षिणे नमः असलाय नमः असलाय नमः मानिते मानदाय नमः मान्याय नमः लोकस्वामिने नमः त्रिलोकते नमः सुविद्याधन्याय नमः सत्यमदसे नमः तराधराय नमः तेजोभृताय नमः तुदीधराय नमः सर्वत्र साम्पराय नमः प्रक्राय नमः निक्राय नमः व्यक्राय नमः नैवेशलिंगाय नमः। चतुर्भावाय नमः चतुर्हृदयभ्यो नमः जगते समागमदाय दुर्तराय नमः ओम दुर्लभाय नमः दुरारिक्रमाय नमः ओम दुराभाषाय दुरारिग्ने शुभंगाय लोकसारंगाय नमः सुंदराय नमः नंदवर्तनाय निंदकर्म महाकर्णे दुदगम्य नमः ओम कृतागमाय नमः नमः सुंदराय नमः ओम रत्नानाभाय श्लोकाय नत्याय नमः शृङ्गनाय नमः जयन्त्याय नमः सर्वज्ञाय नमः सर्ववन्देवाय नमः क्षोभ्याय नमः सर्वागेश्वरेश्वराय महाकृताय महालक्ष्मी महाभूताय महानिधे कुन्दाय नमः कुन्दाय नमः ओम पर्जन्याय नमः गुणाय नमः नीलाय नमः परुषाय नमः सर्वज्ञाय नमः सर्वमुखाय नमः सुलभाय नमः सुलभाय नमः सत्याय नमः ओम शत्रुघ्नापनाय नमः नक्षत्राय नमः उदम्बराय नमः सत्याय नमः शाणुराक्षाय नमः ओम सहस्राक्षाय सप्तदिव्याय नमः सप्तैदशाय नमः ओम सप्तवारणाय नमः मूर्ति अनगाय नमः चेष्मदे भयकृते भयनाशनाय नमः ओम अनगाय नमः प्रदय नमः कृशाय नमः स्थूलाय नमः गुणप्रदाय निर्गुणाय नमः महादय नमः ओम अत्रोच्चाय नमः स्वस्तिदाय नमः स्वस्त्याय नमः पराक्रमशाय नमः सर्वतनपारप्रदय नमः ओम गतिशाय नमः योगिनी नमः योगिशाय नमः सर्वकामाय नमः श्रमाय नमः श्रमाय नमः शमाय नमः सुवर्णाय नमः ओम वायुवानाय नमः धनुत्राय नमः धनुर्वेदाय नमः दण्डाय नमः दमित्राय दमाय नमः पराजिताय नमः सर्वसाय नियन्त्रण नियमाय नमः नियमाय नमः सत्य सत्य विगाय नमः सत्याय नमः सत्यधर्मपराय नमः अभिप्राय नमः प्रियर्थाय नमः अर्हाय नमः प्रियकृते बुद्ध्यर्थनाय नमः ओम व्यासगतये नमः ज्योतिषे नमः सुशीये नमः सुदर्शे नमः भे नमः प्रभे नमः रोषणाय नमः सूर्याय नमः सुमित्राय नमः रघुलोचनाय नमः अनन्ताय नमः ओम सुदर्शे नमः भोक्त्रे नमः ओम नैकजाय नमः अग्रजाय नमः निर्विघ्नाय नमः सदामुष्णे लोकाधिष्ठाय नमः अद्भुताय नमः सनातन सनातनाय प्रभे नमः ओम कव्ये नमः अभ्याय नमः स्वस्तिदाय नमः ओम स्वस्तिकृते नमः स्वस्तिब्जे नमः स्वस्तिदक्षिणाय त्रिकुण्डलिने नमः चक्रे नमः ओम विक्रमे मूर्तिधासनाय सप्ताधिकाय नमः सप्तसायिने सुशीराय नमः सर्वदेवराय पुराय नमः दक्षिणाय दक्षिणामराय नमः ओम नित्वर्थमाय नमः उदरयाय नमः पुण्यश्रामणवितनाय उत्तराय नमः दुष्कृते पुण्याय नमः दुष्स्वप्नाशनाय विरक्णे नमः रक्षणाय नमः सप्तयो नमः जीवाय नमः ओम पर्यावरणानन्दरूपाय अनन्तश्रेय चतुष्टय दिशाय नमः ओम अनादे भूर्भुवाय नमः लक्ष्म्यै नमः श्रीरामजनयाय जन्मादे भीमाद्य पराक्रमाय नमः ओम आधारनिलयाय नमः ओम दात्रे नमः ओम प्रजागराय नमः ओम पुष्पराय नमः ओम द्वाराय नमः सप्तसाराय नमः प्राणदाय नमः प्रणाय नमः प्रणाय नमः प्राणनिलयाय नमः नक्ते प्राणदेवाय नमः तत्पाय नमः तत्पदे नमः ओम एकात्मने जन्मोदरा पूर्वस्त्रय नमः धाराय नमः ओम सवित्राय नमः प्रतामः ज्ञान नमः जपते नमः जघने नमः ओम जवानाय नमः जपते नमः जपते नमः जिने नमः जपजे नमः ओम केशाय कृते नमः ज्ञान मन्नाय मन्नदाय स्वामी जादाय नमः विघानाय सामगाय नमः ओम त्यारकी नन्दनाय नमः श्रेष्ठाय नमः सुदेशाय भावनाय सुन्दने नमः नन्दिने नमः शक्ते नमः सागराय नमः ओम गदावहनाय नमः ओम अक्षोभ्याय नमः सर्वप्रणदाय नमः ओम वनमाली कदीशाङ्गे चण्डी शक्रेशनन्दरी श्रीमान् नारायण विष्णु वासुदेवो विरक्षतु। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रजामि त्वा सर्वादेभ्यो मोक्षयिष्यामि। கண்ணன் கண்கை நம்மனோடு என்னும் திருநாமம் தின்னம் நாரணமே சர்வம் நமநீரமே।